అస్మత్ పరమేష్టు గురుభ్యో నమః. అస్మత్ సర్వగురుభ్యో నమః. శ్రీమతే రామానుజాయ నమః. శ్రీ పరాంకుశదాసాయ నమః. శ్రీమద్ వ్యామనమునయే నమః. శ్రీరామమిశ్రాయ నమః. శ్రీ పుండరీకాక్షాయ నమః. శ్రీమన్నాథమునయే నమః. శ్రీమతే షఠగోపాయ నమః. శ్రీమతే విశ్వక్సేనాయ నమః. శ్రియై నమః. శ్రీధరాయ నమః. ఓం నమో వెంకటేశాయ పద్మావత్యై నమః. శ్రీశేష పక్షీశ్వర పద్మగర్భ సేనేశముఖ్యాన్ ప్రతిబోధయంతాం శ్రీ పాంచరాత్ర ఆగమ శాస్త్రమాద్యం విష్ణం సదాహం శరణం ప్రపద్యే. దర్భేశ్వాసీనః దర్భాంధారజమానః పవిత్రః ప్రాణానాయమ్య. ఒక్కసారి ముక్కు మూసుకోండి అందరూ. ఓం భూః ఓం భవః ఓం సవః ఓం మహః ఓం జనః ఓం తపః ఓం సత్యమోం తత్సవితుః వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ జ్యోతిరసః అమృతం బ్రహ్మ పూర్భవస్సువరోం. వదిలేయండి, ఇట్లా పెట్టుకోండి. శ్రీ గోవింద గోవింద గోవిందాయ నమః. మహావిష్ణోః ఆజ్ఞయా ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయ పరార్థే శ్రీ శ్వేత వరాహ కల్పే వైవస్వత మన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భరతవర్షే భరతఖండే మేరోః దక్షిణదిగ్భాగే శ్రీరంగస్య ఉత్తరప్రదేశే కృష్ణా కావేరీ మధ్యదేశే ఆదివరాహక్షేత్రే సువర్ణముఖరీ నదీ సమీపే తిరుసుకగ్రామే శ్రీ పద్మావతి నాయక్యాః సన్నిధౌ భగవత్ భాగవత ఆచార్య సన్నిధౌ అస్మిన్ వర్తమాన వ్యవహారిక చాంద్రమాణేన ప్రభవాది సృష్టి సంవత్సరాణం మధ్యే శ్రీ విశ్వావసు నామ సంవత్సరే దక్షిణాయనే శరదృతౌ కార్తీకమాసే శుక్లపక్షే పంచమ్యాం మూలా నక్షత్ర యుక్త వాసరః వాసరస్తు భానువాసరే శుభనక్షత్ర శుభయోగ శుభకరణ ఏవం గుణ సకల విశేషేణ విశిష్టాయాం అస్యాం శుభతిథౌ శ్రీమాన్ గోత్రోద్భవస్య నక్షత్రోద్భవస్య నామధేయస్య. మీ గోత్రము పేరు నక్షత్రం చెప్పుకోండి మనస్సులో. చెప్పండి. మమ కుటుంబస్య క్షేమః స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్య అభివృద్ధి సిద్ధ్యర్థం ధర్మ అర్థ కామ మోక్ష చతుర్విధ ఫలపురుషార్థ సిద్ధ్యర్థం మమ గృహే సర్వమంగళ కార్యాణి అనుకూల సిద్ధ్యర్థం మమ గృహే సకల శత్రు శోక నివారణ సిద్ధ్యర్థం మమ గృహే సకల భూత ప్రేత పిశాచి బాధ నివృత్తి సిద్ధ్యర్థం మమ గృహే సకల విషహరణ నివారణ సిద్ధ్యర్థం మమ గృహే సకల సంపత్కర సిద్ధ్యర్థం మమ గృహే సకల విద్యా ప్రాప్తి ద్వారా అఖండ ఐశ్వర్య స్థిర నివాస సిద్ధ్యర్థం శ్రీ పద్మావతి నాయక్యాః సన్నిధౌ ప్రాతఃకాల ఆరాధన అనంతరం శ్రీ విష్ణు పద్మ కపింజల సంహితోక్త శ్రీపాంచరాత్ర ఆగమోక్త కళ్యాణ మహోత్సవం ఆచార్య ముఖేన కరిష్యే. ప్రథమతః నిర్విఘ్న పరిసమాప్తి అవాప్తి సిద్ధ్యర్థం విశ్వక్సేన ఆరాధనం కరిష్యే. తతః స్థలశుద్ధ్యర్థం దేహశుద్ధ్యర్థం ఆత్మశుద్ధ్యర్థం ద్రవ్యశుద్ధ్యర్థం శుద్ధ్యర్థం శుద్ధి పుణ్యాహ వచనం కరిష్యే. తదంగత్వేన కన్యాదాన మహోత్సవం ఆచార్య ముఖేన కరిష్యే ఇది సంకల్ప్య. మీరందరూ అమ్మవారిని ప్రార్థన చేసుకోండి. श्री गुरुभ्यो नमः। श्री श्रीवत्सांकितं हृदि भावयामि। भक्तजनों, भागवत प्रियों, दर्शकों एवं श्रोताओं, आज के शुभ पावन अवसर पर कार्तिक माह के विशेष अवसर पर भगवती पद्मावती देवी तथा भगवान वेंकटेश्वर स्वामी के दिव्य कल्याण महोत्सव में आप सबका स्वागत है। तिरुमल तिरुपति देवस्थान द्वारा आयोजित यह कैंकर्य प्रतिनित्य भगवान को समर्पित किया जाता है। एक ऐसे दर्शक बनने का हमें सौभाग्य प्राप्त हो रहा है। भक्तजनों, श्री वेंकटेश्वरा भक्ति चैनल हिंदी प्रसारण के माध्यम से हम यह दर्शन कर पा रहे हैं, जहाँ पर स्वयं साक्षात जगत जननी वात्सल्य रूपिणी भगवती साक्षात लक्ष्मी स्वरूपिणी पद्मावती देवी तथा भगवान वेंकटेश्वर स्वामी जो तीनों लोकों के नायक है, जो अखिलांड कोटि ब्रह्मांड नायक है, आश्रित वर परिपालक है, जो साक्षात आर्तत्राण परायण भगवान है, वैसे दिव्य प्रभु एवं माता का दिव्य कल्याण महोत्सव यहाँ पर आयोजित किया जा रहा है। जैसे श्री वैष्णव पांचरात्र आगमों के अनुसरित करते हुए विशेष रूप से यह कैंकरी की परिपूर्ति करते आ रहे हैं। यहाँ इस विशेष आयोजन पर भगवान को समर्पित करते हुए आचार्यगण अति विशेष रूप से आगमों को अनुसरित करते हुए श्री विश्वक्सेन आराधना करते हुए भगवान से अनुज्ञा प्राप्त कर निर्विघ्नतापूर्वक विशेष रूप से कल्याणोत्सव की परिपूर्ति होने हेतु उनसे कामना प्रकट करते हुए पूजादि विधि उनको समर्पित कर तत्पश्चात देह शुद्धि, स्थल शुद्धि, भूत शुद्धि, आत्म शुद्धि, दैव शुद्धि इत्यादि शुद्धि कार्यक्रमों के लिए शुद्धि पुण्याह वचन का यहाँ पर कार्यक्रम किया जाएगा। उस पर दिव्य कलश में भगवान श्री वरुण का आवाहन कर उनका पूजनादि क्रियाएं करेंगे। तत्पश्चात उनको उपचार समर्पित करने के पश्चात उस दिव्य कलश के जल से शुद्धि पुण्यावचन के दिव्य कार्यक्रम को परिपूर्ण किया जाएगा। भक्तजनों, विशेष रूप से इस कैंकर्य की परिपूर्ति करते हुए आचार्यों द्वारा भगवान जो साक्षात नारायण है, जो श्रेयःकांताय कल्याण निधये निधयेर्तिनाम श्री वेंकट निवासाय श्रीनिवासाय मंगलम जैसे कहते हैं, श्री वेंकटाद्रि पर निवास करने वाले सप्तचलाधीश भगवान जो साक्षात श्रीमन नारायण है, जो परमपदनाद के रूप से जाना जाते हैं, वैसे दिव्य प्रभु नारायण के दिव्य अंश शालिग्राम रूपधारी भगवान वेंकटेश्वर बालाजी का यहाँ आगमन सिंहासन पर किया जाता है। तत्पश्चात वधू के रूप में माता जो विष्णुपत्नी जगन्माता विष्णुवक्षस्थल स्थिते पद्मासने पद्महस्ते पद्मावती नमोस्तुते जैसे कहते हैं, भगवती जो विष्णु की प्रिया है, प्रिय पत्नी है, जगन माता है, वैसी देवी जो साक्षात भगवान विष्णु के वक्षस्थल में वास करती हो, वैसी दिव्य देवी पद्मासने पद्महस्ते जो पद्मासन पर विराज रही हो और जिनके करों में हस्तों में पद्म विराज रहे हो, वैसी भगवती पद्मावती नमोस्तुते, वैसी देवी पद्मावती को हम प्रणाम करते हैं। भक्तिजनों, भगवती जो साक्षात जगत जननी है, वह देवी सर्वज्ञे सर्ववरदे सर्वमंगलदायिनी सर्वसम्मानिते देवी पद्मावती नमोस्तुते जैसे रूप में विराज रही है। जैसे सर्वज्ञे सर्ववरदे, समस्त चराचर मंडल का संपूर्ण ज्ञान जिसको हो, और सर्ववरदे जो भगवती समस्त चराचर सृष्टि पे अपने वात्सल्य कृपा की बरसात करवाती हो, वैसी देवी सर्वमंगलदायिनी जो भगवती सर्व शुभों का रूप हो और जो शुभत्व को प्रदान करे, वैसी देवी भगवती सर्वसम्मानिते देवी समस्त लोकों में जो सम्मान पाती हो, वैसी भगवती पद्मावती को हम प्रणाम करते हैं। आचार्यों द्वारा वधू वर सुवर्जुनः पवित्रेण विचर्षणिः यः पोतः स पुनातु मा पुनन्तु मा देव जनाः पुनन्तु मणवो धिया पुनन्तु विश्व आयवः जातवेद पवित्रवत् पवित्रेण पुनाहिमा शुक्रेण देवदीद्यत् अग्ने क्रत्वा क्रतो गुम्रणो यत्ते पवित्रमर्चुषि अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनते देव्यागोत् यस्यै बह्वे स्तन्वो वेदपृष्ठाः तया मदन्तः सदमात्येष मयज्ञस्यामपतयोरयेणां वैश्वानरो रश्मिभर्मा पुनात् पादप्राणेन शिरोमयो भूः द्यावा पृथिवे पयसापयोभिः ऋतावरी यज्ञये मा पुनीतां बृहद्भ्यः सवितस्त्रभिः वरिष्ठैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनत येनापो दिव्यङ्गशः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमाने रध्येति ऋषिभिः सम्भृतगुं सर्वगुं सपोतमश्नाति स्वदितं मातरिष्वणां पावमानेर्यो अध्येति ऋषिभिः सम्भृतगुं तस्मै सरस्वते दुहे क्षीरगुं सर्पिर्मदोदकं पावमाने स्वस्तयनेः सुदुर्घाहि पयस्वतीः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगुं हितं पावमानेर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्थयन्तु नः देवैर्देवैः समाभृताः पावमाने स्वस्तयनेः सुदुर्घाहि घृतस्तुतः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगुं इदं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं सदोद्यामगुं हिरण्मयं तेन ब्रह्मविदो वयं पोतं ब्रह्म पुनीमहे इन्द्रसुनीति सह मा पुनातु सोमस्वस्त्या वरुणः समीच्या यमो राजा प्रवृणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छंयोर्वृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातु भेषजं षण्णो अस्तु द्विपदे षञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः। स्वाहा सिज्ञह्यस्यादित्यवणे स्वाहा सिज्ञह्यास्य ब्रह्मवणे क्षत्रवणे स्वाहा सिज्ञह्यास्य सुप्रजावणे रायस्पोषवणे स्वाहा सिज्ञह्यस्यावाह देवान्यजमानाय स्वाहा भूतेभ्यः स्वाहा ध्रुवोऽस्य पृथिवीं ध्रुवक्षितस्यन्तरिक्षं अच्युदक्षिदासि दिवं द्रज्ञाग्नेर्भस्मास्यग्नेः पुरेशमसि युञ्जते मन उत युञ्जते धियो विप्रा विप्रस्य बृहतो वे पश्चितः विहोत्राः दधे वयुना विदेकयन्महे देवस्य सवितुः परिष्टुतिः इदं विष्णुर्विचक्रमे त्रेधानि दधे पदम् समोक्लमस्य पाज्ञसुरे स्वाहा। इरावते धेनुमतेः भूतज्ञसो यवसिने मनवेद षष्ट्यां यस्कप्नारोदसे विष्ण एते ददर्ध पृथिवी मभितो मयोघै स्वाहा। देवश्रुतो देवेष्वघोषतम् प्राचीं प्रेतमध्वरं कल्पयन्ति ऊर्ध्वं यज्ञं नयतं मा जह्वरतम् स्वं गोष्ठमावादतं देवे दुर्य आयुर्मा निर्वादिष्टं प्रजां मा निर्वादिष्टम् अतारमेधान् वर्ष्मन् पृथिव्याः विष्णोर्नुकं वीर्याणि प्रवाचं यः पार्थिवाणि विममे प्रजाज्ञसे यो अस्याभायदुत्तरज्ञसधस्थं विचक्रमाणस्त्रेदोर्गयो विष्णवे त्वा दिवो वा विष्णु उत वा पृथिव्यामहो वा विष्णु उरोरन्तरिक्षात् उभाहि हस्तावसो न प्रणस्वा प्रयच्छ दक्षिणादोतसव्यात् विष्णवे त्वां प्रतद्विष्णुस्तवते वीर्येण मृगो न भीमः कोचरो गिरिष्ठाः यस्य ऋषु त्रिषु विक्रमाणेष्वधिक्षियन्ति भुवनानि विश्वा। विष्णोः रराटमसि विष्णोः स्नप्त्रे स्थ विष्णो स्योरसि विष्णोर्ध्रुवोऽसि वैष्णवमासि विष्णवे त्वा देवस्य त्वा सवितुः प्रसवेष्विनोर्बाहुभ्यां पोष्णाहस्ताभ्याम् आददेनार्यासिदमहज्ञरक्षसो ग्रीवा अपे गृन्दामे बृहन्नासि बृहद्रावा बृहदेमिन्द्राय वाचं वद रक्षोहणं बलगहनं वैष्णवीम् इदमहन्तं बलगमुद्वापामि यन्नो निष्योऽयममात्यो निजघान इदमहन्तं बलगमुद्वापामि यन्नः समानो यमसमानो निजघान इदमहन्तं बलगमुद्वापामि यन्नः सबन्धुर्यमसा बन्धुर्निजघान इदमहन्तं बलगमुद्वापामि यन्नः स जातो यमसा जातो निजघानोत्कृत्य केरमे स्वरालसि सपत्नः सत्ररालस्य भीमातिः जनरालसि रक्षोहा सहर्वरालस्य मित्रः रक्षोहणो बलगहनः प्रोक्षामि वैष्णवान् रक्षोहणो बलगहनो वानयामि वैष्णवान् रक्षोहणो बलगहनो वस्त्रनामि वैष्णवान् रक्षोहणो बलगहना उपादधामि वैष्णवे रक्षोहणो बलगहनो पर्योहामि वैष्णवे वैष्णवमासि वैष्णवास्था देवस्य त्वा सवितुः प्रसवेष्विनोर्बाहुभ्यां दोष्णाहस्ताभ्याम् आददेनार्यासीदमहज्ञरक्षसो ग्रीवा अपे गृन्दामि यवोऽसि यवयास्मद्वेषो यवयाराधेः दिवे त्वान्तरिक्षाय त्वा पृथिव्यै त्वा शुद्धं तां लोकाप्येतृषदनाप्येतृषदनमसे उद्दिवग्रस्तभानान्तरिक्षं प्रणदृग्गः स्वपृथिव्याम् युतानस्त्वा मारुतो मे नोतु मित्रावरुणो ध्रुवेण धर्माणां ब्रह्मवने त्वा क्षत्रवने रायस्पोषवने पर्योहामि। ब्रह्माद्रज्ञः क्षत्रं द्रज्ञ आयुर्द्रज्ञः प्रजां द्रज्ञः ध्रुवास ध्रुवोऽस्मिन् यजमान आयतन भूयात् घृतेन द्यावा पृथिवे पौर्यधामिन्द्रस्य छदिरस्य विश्वजनस्य छाया परित्वा गिर्वणो गिर इमा भवन्तु विश्वतः वृद्धायो मनोवृद्धायो जुष्टा भवन्तु जुष्टायः इन्द्रस्य स्योरसेन्द्रस्य ध्रुवोऽसि ऐन्द्रमासे वैश्वदेवमासे विभोरसि प्रवाहनो वह्निरसि हव्यवाहनः स्वात्रोऽसि प्रजतास्तुतोऽसि विश्ववेदाः उसिगासि कविरङ्घारिरसि बम्बारिः अवस्योरसि दुवस्वाञ्छुन्ध्योरसि मार्जालेयः ततधामासि स्वज्योतिः समुद्रासि विश्वव्यजाः अजोस्य कपादयरसि बुध्न्याः सम्रालसि स्वरालसि सारस्वतोत्तोत्सौ प्रावतम् सम्रालसि कृशानुपरिषद्योऽसि पवमानः नभोऽसि प्रतक्वा मृष्टोऽसि हव्यसोदनः सामोऽस्योऽसि विश्ववेदा पूर्णातिरिक्तस्य प्रतिष्ठा अग्नायः सगरास्थ सगरेण नाम्नारौ ग्रेणानेकेनां पातमाग्नयप्य प्रथमाग्नयो नमो वास्त्वमामाग्नाशिष्टा ज्योतिरसि विश्वरूपं विश्वेषां देवानाग्नसमित् त्वज्ञसोमतनो क्रुद्धोद्वेषोभ्योऽन्यकृतेभ्यः पुरयन्तासि वरोधज्ञ स्वाहा जुषाणो अप्तुराज्यस्य वेतु स्वाहा अग्नेनया सुपथाराये अस्मान् विश्वानि देव वयुनानि विद्वान् योऽध्यस्मज्जोहराणमेनो भूयिष्ठां ते नम उक्तं विधेम अयं अग्निर्वरे वस्कृणोत्वयं रथः पुरयेत्वप्रभिन्दन् अयं वाजां जयतु वाजसाता अयज्ञशत्रून् जयतु जर्हृषाणः स्वाहा। उर्विष्णो विक्रमस्वोरुक्षयाय नस्कृधि घृतं घृतयोने पिब प्रप्र यज्ञपादिन्दिरस्वाहा। देव सवितरेष ते सोमस्तज्ञ रक्षस्व मा त्वा दभन् एतत्त्वं एव सोमदेवो देवां उपागाः इदमहं मानुष्यान् सहराय स्पोषेण स्वाहा निर्वरोणस्य पाशान् मुच्ये अग्नेः व्रतपास्ते व्रतपाः यातवतनोर्मय्यभोदेशा सा त्वयि या मम तनो त्वय्यभोदियज्ञसामयी यथा यथन्नो व्रतपते व्रतान्यनो मे दीक्षा दीक्षापतिरमग्नस्तानुतपस्तपस्पतिः। उर्विष्णो विक्रमस्वरक्षयाय नस्कृधे घृतं घृतयोने पिब प्रप्रयज्ञपादिन्दिरस्वाहा। अत्यन्यस्त्वा उपागाम अर्वात्वा परेभ्यः परोपरेभ्यः तन्त्वा जुषामहे देववनस्पते देवयज्ञायै देवात्वा देवयज्ञायै जुषन्तां विष्णवे त्वा ओषधेत्राय स्वस्वधिते मैनग्राहिग्रसेः रक्षसां भागोऽसि निरस्तज्ञो रक्षः इदमहज्ञरक्षोभितिष्ठामिदमहज्ञरक्षो वबते अन्यां उपागम् अर्वात्वा परेभ्यः परोपरेभ्यः तन्त्वा जुषामहे देववनस्पते देवयज्ञायै देवास्त्वा देवयज्ञायै जुषन्तां विष्णवे त्वा ओषधेत्राय स्वस्वदेते मैनज्ञासेः शिवं माले घेरन्तरिक्षं माहिज्ञासे पृथिव्या सम्भव अयज्ञाहित्वा स्वदेते जान प्रणिनाय महते सौभागाय अतस्त्वं देव वनस्पते शतवल्शो विरोह सहस्रवल्शा विभयज्ञ तुहेमा देवस्य त्वा सवितुः प्रसादेष्विनोर्बाहुभ्यां वोष्णाहस्ताभ्याम् आददेनार्यासेदमहज्ञरक्षसो ग्रीवा अपेकृन्दमे यवोऽसि यवयास्मद्वेषो यवयारादेः निवे त्वान्तरिक्षाय त्वा पृथिव्यै त्वा शुन्धन्तां लोकाः पितृषदा नमसे अग्रे निरसि स्वामेषमुन्मद्रुणामेतस्य वित्तादधित्वा स्थास्यते देवस्त्वा सपितामध्वा नक्त्वा स्वपिप्पलाभ्यस्तौषधेभ्यः दिवमग्रेणास्पृक्ष आन्तरिक्षं मध्येन प्रापृथिवीमुपारेण दृग्गृहेः याते धामान्युष्मसि गमध्यै यत्र गावो भूरे शृङ्गायसः अत्र हैतदोरुगायस्य विष्णोः परमं पदमवाभारि भूरे ब्रह्मवने त्वा क्षत्रवने रायस्पोषवने पर्योहामि ब्रह्मद्रग्नः क्षत्रं मृग् आयुर्द्रग्नः प्रजां मृग्नः विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य युज्य सखा तद्विष्णोः परमं पदगुं सदा पश्यन्ति सूरयः दिवेव चक्षुराततम् तद्विप्रासो विपण्यवो जागृवागुंसस्समिन्धते विष्णोर्यत्परमं पदम्। परेदुलभोरथोऽस्मां अश्नोतु विश्वतः। पद्मावती पाहि अलर्मेल मंगा। भक्तजनों, आचार्यों द्वारा इस क्रियमाण विशेष कैंकर्य में भगवान को समर्पित करते हुए अतिरमणीय रूप से आवाहनादि क्रियाओं के पश्चात मधुपर्क आदि समर्पित कर भगवान के दिव्य चरण को यहाँ पर धुले गए हैं। तत्पश्चात विशेष रूप से माता का यहाँ पर कन्यादान किया जा रहा है, जहाँ पर माता का हाथ प्रभु के हाथ में थमाकर पुष्प मालिका की सहायता से अति विशेष रूप से नूतन वधु वरों का यहाँ पर गोत्र नामों का उच्चारण करने के पश्चात अति रमणीय रूप से यहाँ पर कन्याम कनक संपन्नाम कनकाभरणैर्युताम दास्यामि विष्णवे तुभ्यम ब्रह्मलोक जिगीर्षया। हे विष्णु स्वरूप भगवान, हम आपको हमारी पुत्री प्रदान करते हैं ताकि आप हमें ब्रह्मलोक की प्राप्ति दे सको। ऐसे दिव्य संकल्पों के साथ विशेष रूप से यह कैंकर्य परिपूर्ण किया जाता है, जहाँ पर अति सुंदर रूप से आचार्यों द्वारा श्रीफल अर्थात नारियल फल के ऊपर जल एवं दुग्ध से अभिषेक कर दिव्य संकल्प लिया जाएगा तथा प्रथमावलोकन के दिव्य मुहूर्त का भी यहाँ पर आयोजन किया जाता है, जहाँ पर प्रभु एवं माता के बीच एक वस्त्र को रखकर उनके बीच प्रथम बार उनका दर्शन करवाते हैं, एक दूसरे का मुखौटे का वहाँ पर दर्शन करवाते हैं, जहाँ पर यह कहा जाता है कि वधू वर प्रथम बार एक दूसरे के दर्शन कर रहे हो। यह विशेष क्रिया को प्रथमावलोकन ऐसे करके इस विधि का नाम रखा गया है। तत्पश्चात आचार्यों द्वारा यहाँ पर मधुपर्क आदि समर्पित करने के पश्चात भगवान से अनुज्ञा प्राप्त करने हेतु विशेष रूप से अग्नि प्रतिष्ठापना कर भगवान नारायण को उद्देशित करते हुए हवन करेंगे। तत्पश्चात विशेष रूप से इंद्रादि दिक्पालक देवताओं को इत्यादि अन्य देवताओं को यहाँ पर विशेष हविर समर्पित करने के पश्चात अनुज्ञा प्राप्त कर विशेष रूप से मंगल सूत्रों का यहाँ पर अभिषेक आदि क्रियाएं करेंगे। तत्पश्चात परमं पदं सदा पश्यन्ति शौरयः दिवेव चक्षुराततं परिवीरसि परित्वां देवैर्विशो व्ययन्तां परिमय्यजमानरायो मनुष्याणां दिवसोऽनुरस्येषते पृथिव्यां लोक आहारण्यस्ते पशुः उपावेरस्युपा देवान् देवैर्विषप्रागुरुषिजो वह्ने तमान् देवत्वष्टर्भूरे ते समेदुसलक्ष्मा यद्विषो रूपं भवाति देवत्रायुन्तमवसे सखायो नु त्वा माता पितरो मदन्तु समुद्रं गच्छ स्वाहा देवज्ञ गच्छ स्वाहा अन्तरिक्षं गच्छ स्वाहा वरुणो गच्छ स्वाहा अहोरात्रे गच्छ स्वाहा छन्दाग्नि गच्छ स्वाहा द्यावा पृथिवी गच्छ स्वाहा सोमं गच्छ स्वाहा यज्ञं गच्छ स्वाहा नभो दिव्यं गच्छ स्वाहा अग्न्यं वैश्वानरं गच्छ स्वाहा मनो मेहार्द्यच्छ दिवन्त धूमो गच्छ त्वन्तरिक्षं ज्योतिः पृथिवीं भस्मना प्रणस्वाहा मापो मौषाधेर्हिज्ञसेर्धाम्नो धाम्नो राजज्ञ ततो वर्णनो मुञ्चां यदाहुरग्न्या इति वरुणे देशपामहे ततो वर्णनो मुञ्चां सुमित्रिया न आप ओषधयः सन्तु दुर्मित्रियास्तस्मै सन्तु योऽस्मान् वेष्टियं च वयं विष्मः इदमापः प्रवाहत यत्किञ्च दुरितं मयि यद्वाहमापि दुद्रोह यद्वा शेप उतानृतम् हविष्मादेरिमा आपो हविष्मां आविवासति हविष्मां देवो अद्वारो हविष्मां अस्तु सूर्यः अग्नेर्ओपन्नगृहस्य सदसि साधयामि इन्द्राग्न्योर्भागधेये स्थमित्रावरुणयोर्भागधेये स्थ विश्वेश देवानां भागधेये स्था अमोर्या उपसौर्ययाभिर्वा सूर्यः सह तानो हिन्वन्त्वध्वरं हृदय त्वा मनस त्वा दिवे त्वा सूर्याय त्वा ऊर्ध्वो अध्वरं दिवि देवेषु होत्रा यच्छ सोमराजन् विश्वास्त्वं प्रजा उपावरोह विश्वास्त्वां प्रजा उपावरोहन्तो शृणोत्वग्निः समिधाहवं शृण्वन्त्वापो दिषणाच्च देवीः श्रोता अग्रावाणो विदुषो न यज्ञज्ञ शृणोतु देवः सविता हवं मे स्वाहा देवीरापो अपान्नपाद्यो वा ऊर्म्यर्हविष्याः इन्द्रियावान् मदिन्दमः तं देवेभ्यो देवत्रा दातशुक्रपेभ्यः येषां भागस्थ स्वाहा कार्षेरसि समुद्रस्य त्वाक्षत्या उन्नयामि समापो अद्भिरत्मदसमोषधिभिरोषधीः यमग्न प्रत्समत्यमपावाजेषु यञ्जुनाः शयन्त शश्वतेर्षस्वाहा। देवस्य त्वा सवितुः प्रसवेश्विनोर्बाहुभ्यां वोष्णहस्ताभ्याम् आदधेरावासिगभीरमिममध्वरं कृधेन्द्राय सुषोतमम् उत्तमेन पविनोर्जस्वन्तं मधुमन्तं पयस्वन्तं निग्राभ्यास्तदेव श्रुतस्तर्पयतमा मनो मे तर्पयत वाचं मे तर्पयत प्राणं मे तर्पयत चक्षुर्मे तर्पयत श्रोत्रं मे तर्पयत आत्मानं मे तर्पयत प्रजां मे तर्पयत पशून् मे तर्पयत गणान् मे तर्पयत गणा मे मा वितृषन् इन्द्राय त्वा वसुमते रुद्रवाद इन्द्राय त्वादित्यवाते इन्द्राय त्वाभिमातिघ्नश्येनाय त्वा सोमभृते घ्नये त्वाराय स्पोषदे यत्ते सोमदिविज्योतिर्यत्पृथिव्यां यदुरा अन्तरिक्षे तेनास्मै यजमानायोरुराय क्रुध्यति दात्रे वोचः स्वात्रास्थवृत्रतुरो राधो गोर्ता अमृतस्य पत्न्येः ता देवेर्देवत्रेमयि यज्ञं न यतोपाहुता सोमस्य पिबता माभेर्मा संविद्धा ऊर्जं दत्स्वदिशाने वेड्वेषति वेळयधामोर्जं दधाताम् पाप्माहतो न सोमाः प्रागपागुदगधराक् सर्वतस्त्वादिश आदामन्तो अम्बनिष्पारसमरेर्वेदाम् त्वमङ्गप्रसज्ञशिषो देवस्य विष्टमत्यम् न त्वदन्यो माघवन्नस्ति मर्डितेन्द्र ब्रवीमि ते वचः। वाचस्पतये पवस्व वृष्णो अग्निषुभ्याङ्गभस्ति पोतः देवो देवेभ्यः पवस्व येषां भागोऽसि मधुमतेर्न इषस्कृति यत्ते सोमादाभ्यन्नाम जागृवे तस्मै ते सोम सोमाय स्वाहा। स्वाहोर्वन्तरिक्षमन्वेष्वाङ्कृतोऽसि विश्वेभ्य इन्द्रियेभ्यो दिव्येभ्यः पार्थिवेभ्यः मनस्त्वाष्टु स्वाहा त्वा स्वभवः सूर्याय देवेभ्यस्त्वामरीचिपेभ्य उदनाय त्वा आवा देवेभ्यस्त्वा मरीचिपेभ्यो देवाग्सो यस्मै त्वेले तत्सत्यमुपरिप्लुता भङ्गेनाहतोऽसौ फट्प्राणाय त्वां व्यानाय त्वाम् उपयामगृहेतोऽस्यन्तर्यच्छ मघवन् पाहि सोमम् पुरुष्यरायो वेषो यजस्व ओम श्री पद्मावती देव्ये नमः। सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबिके देवी नारायणी नमोस्तुते। भगवती श्री पद्मावती देवी तथा भगवान वेंकटेश्वर स्वामी के इस कल्याणोत्सव में माता को समर्पित करने वाले दिव्य मंगल सूत्रों का यहाँ पर अभिषेक आदि क्रियाएं किए हैं। तत्पश्चात विशेष रूप से अलंकरण आदि विधियां कर उन पर प्रकृत्यै नमः, विकृत्यै नमः, विद्यायै नमः, सर्वभूतहितप्रदायै नमः, श्रद्धायै नमः, विभूत्यै नमः, इन दिव्य नामों के साथ विशेष रूप से अतिरमणीय रूप से अर्चनादि विधियाँ किए जाएंगे। तत्पश्चात धूप दीप नैवेद्य आरती आदि विधियाँ कर विशेष रूप से भगवान के हाथों माता को वह मंगलसूत्र पहनाया जाएगा। जैसे कहते हैं, वरांकुशौ पाशमभीति मुद्रां करेर्वहन्तीं कमलासनस्तां बालार्ककोटि प्रतिभां त्रिनेत्रां भजेहमाद्यां जगदीश्वरीं ताम। भगवती जो साक्षात लक्ष्मी स्वरूपिणी है, जो देवी पद्मासन पर विराज रही है, जो देवी समस्त समृद्धियों की स्वामिनी है, वैसी भगवती श्री महालक्ष्मी स्वरूपिणी श्री भगवती पद्मावती देवी को पहनाए जाने वाले दिव्य मंगल सूत्रों का यहाँ पर पूजन आदि विधियाँ कर रहे हैं। तत्पश्चात विशेष रूप से भगवान के हाथों वह मंगल सूत्र माता को पहनाए जाएंगे। मांगल्यम तंतुनानेना लोकरक्षण हेतुना के दिव्य संकल्प से समस्त लोकों की रक्षणा हेतु माता को वह दिव्य मंगल रोचनो रोचमान शोभन शोभमान कल्याणः। నిట్టూరు పుల విసరుచును ఒలు। मित्रावरुणा सुतः सोमहृतां वृद्धः ममे देह श्रोतव्यहम् उपयामगृहे दोसि मित्रावरुणाभ्यां त्वा राया वयज्ञसा सवाज्ञ सोमदे महव्येन देवाय वासेन गावाः तां धेनुं मित्रावरुणा युवन्नो विश्वाः दत्तमनापस्फरन्ते एष ते योनिर्ऋतायुभ्यां त्वा यावाङ्कसा मधुमत्यस्वेना संवृतावती तया यज्ञं मे मिक्षतम् उपयामगृहेतोऽस्यश्विभ्यां त्वेषते योनिर्माद्वेभ्यां त्वा तं प्रत्नथाः पूर्वथा विश्वधेमथा ज्येष्ठताद्यं परिषदग्नस्वर्विदम् प्रतेचेनं वृजनं दोहसे धुने मासुञ्जयं तमनुया सुवर्धसे उपयामगृहेतोऽसि षण्डायत्वा एष ते योनिर्विरतां बाह्यपामृष्टषण्डो देवास्त्वा शुक्रपप्रणयन्त्वना दृष्टासि सुवीरो वीरान् रजनयन् वरेह्यभिरायस्पोषेण यजमानं संजग्मानो दिवा पृथिव्या शुक्र शुक्रशोजुषा निरस्तषण्ड शुक्रस्य निष्ठानामसि अच्छन्नस्य ते देव सोम सुवीर्यस्य रायस्पोषस्य दधितारस्यामाम् सा प्रथमा सज्ञस्कृतर्विश्ववारासप्रथमो वरुणो मित्रो अग्निः सप्रथमो बृहस्पतिश्चिकित्वाग्नस्तस्मा इन्द्राय सुतमाजोः तस्वाहा सम्पन्दः त्रामधोर्यत्स्वेट्टं यत्सुभृतं यत्स्वाहा। ते अग्ने समिध सप्तजिह्वा सप्तर्षय सप्तधाम प्रियाणि सप्तहोत्राः सप्तदा त्वा यजन्ति आपृणस्वा घृतेन विचक्रमे त्रेदानि ददे पदं समोढमस्य पागं सुरे पूर्णाहुतिमुत्तमाञ्जहोते सर्वं वै पूर्णाहुते सर्वमेवाप्नोति अधो इयं वै पूर्णाहुते अस्यामेव प्रतितिष्ठति। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। చేసి। नाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद। प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। ॐ नमो।